ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमज्जाम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमपह्वये श्रीर्मा देवी जुषदाम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्धाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् विशसा ज्वलन्तीम् त्रयम् लोके देवदुष्टामुदाराम् ताम् पद्मदेवीम् शरणमहम् प्रपद्ये लक्ष्मीर्मेणस्य ताम् त्वाम् वृणे आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः